ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿ ಓಂ. ಇತಃ ಪೂರ್ವಂ ಕರ್ಣಸ್ಥಾನಯೋಃ ನಿರೂಪಣಂ ಕೃತಂ. ಇದಾನೀಂ ಮಯಾ ಪ್ರಯತ್ನಸ್ಯ ನಿರೂಪಣಂ ಕ್ರಿಯತೆ. ಪ್ರಯತ್ನಃ ಪ್ರಯತನಂ ಪ್ರಯತ್ನಃ ಪ್ರಯತ್ನಃ ದ್ವಿವಿಧಃ ಆಭ್ಯಂತರಃ ಬಾಹ್ಯಶ್ಚ ಇತಿ ಪೂರ್ವಮುಕ್ತಂ. ತತ್ರ ಆಭ್ಯಂತರ ಪ್ರಯತ್ನಃ ಚತುರ್ವಿಧಃ ಸ್ಪೃಷ್ಟತಾ ಈಶಸ್ಪೃಷ್ಟತಾ ವಿವೃತತಾ ಸಂವೃತತಾ ಚ ಇತಿ. ಏವಂ ಬಾಹ್ಯಪ್ರಯತ್ನಃ ಅಷ್ಟೌ ವಿಧಾಃ ವಿವಾರಃ ಶ್ವಾಸಃ ಅಘೋಷಃ ಸಂವಾರಃ ಘೋಷಃ ನಾದಃ ಅಲ್ಪಪ್ರಾಣಃ ಮಹಾಪ್ರಾಣಃ ಇತಿ. ಏವಂ ಪುನಃ ತ್ರಿವಿಧಃ ಉದಾತ್ತಃ ಅನುದಾತ್ತಃ ಸ್ವರಿತಶ್ಚ ಇತಿ. ಏತೆ ತ್ರಯಃ ಸ್ವರಾಣಾಂ ಏತೆ ಅಷ್ಟೌ ವ್ಯಂಜನಾನಾಮೇವ. ಅತ್ರ ಮಯಾ ಆಭ್ಯಂತರಪ್ರಯತ್ನಃ ಅತ್ರ ನಿರೂಪ್ಯತೆ. ಇದಾनीं ತತ್ರ ಅಸ್ಯ ಪ್ರಯತ್ನಸ್ಯ ಆಭ್ಯಂತರಪ್ರಯತ್ನಃ ಇತಿ ಕುತೋ ನಾಮ ಇತಿ ಪ್ರಶ್ನಃ. ಕುತಶ್ಚೇತ್ ಪ್ರಯತ್ನಃ ಆತ್ಮನಿ ವರ್ತಮಾನಃ ಧರ್ಮಃ. ಅತಃ ಆತ್ಮನಃ ಪ್ರಯತ್ನಃ ಪರಂ ಆಸ್ಯ ಪ್ರಯತ್ನಃ ಇತಿ ಕಥमुच्यते इति चेत् पूर्वमेव उक्तं ओष्ठमारभ्य काकलकपर्यन्तं यः भागः अस्ति सः भागः आस्यमित्युच्यते इति. यदा आत्मकृतेन आत्मा प्रयतते तर्हि तस्य कार्यं नाम करणस्थानयोः संयोगादिरूपं कार्यम् अत्र भवति, आस्ये भवति. अत एव एतेषाम् आस्यप्रयत्नाः आभ्यन्तरप्रयत्नाः इति नाम. एते च आस्यभवत्वात् आभ्यन्तराः आस्यप्रयत्नाः इति च उच्यन्ते. प्रयत्नकार्यस्य स्थानस्पर्शादेः आस्यभावित्वात् प्रयत्नस्यापि उपचारेण आस्यभावित्वम्. अत्र आभ्यंतर प्रयत्नः चतुर्विधः स्पृष्टता ईशस्पृष्टता विवृतता संवृतता च इति पूर्वमुक्तं. तत्र स्पृष्टता नाम का इति चेत् करणम् आत्मकृतेन येन प्रयत्नेन स्थानानि स्पृशति सः प्रयत्नः स्पृष्टः प्रयत्नः इत्युच्यते. अत्र अनेन प्रयत्नेन कादयः मावसानाः वर्णाः व्यज्यन्ते. एतेषां नाम इदानीं करणस्थानयोः संयोगादेव अस्य संयोगजनकत्वात् अस्य प्रयत्नस्य आभ्यन्तर स्पर्शप्रयत्नः इति नाम स्पृष्टप्रयत्नः इति नाम. यदा करणस्थानयोः संयोगादेव एते जायन्ते इति कृत्वा एतेषां स्पर्शाः इत्यपि नाम. अनेन प्रयत्नेन व्यज्यमानानां वर्णानां स्पर्शाः इति नाम कादयो मावसानाः. अत्र दर्शितुं शक्यते. इदं कण्ठस्थानम्, इदं जिह्वामूलं. जिह्वामूलं यदा कण्ठस्थानं स्पृशति तर्हि कवर्गः उत्पद्यते. एतत्तु अनुभवसिद्धं क इत्युच्यते चेत् जिह्वामूलं तालु कण्ठस्थानं स्पृशति. अतः अस्य संयोगः अस्ति. अतः अस्य स्पृष्टप्रयत्नः. एवं चवर्गस्यापि इदं जिह्वामध्यं. जिह्वामध्यं यदि तालु स्पृशति तर्हि चवर्गः उत्पद्यते. च इति च इत्युच्यते. एतत्तु अनुभवसिद्धमेव. एवं टवर्गः अपि. टवर्गः यदि जिह्वोपाग्रः अथवा जिह्वाग्रः अधः यदि मूर्धानं स्पृशति तर्हि टवर्गः उत्पद्यते. ट ट एतदपि अनुभवसिद्धमेव. एवं तवर्गस्य यदि जिह्वाग्रः दन्तमूलं स्पृशति तर्हि तवर्गः उत्पद्यते. त त इति. एवं पवर्गस्यापि ओष्ठयोः संयोगे सति पवर्गः उत्पद्यते. तत्तु सर्वम् अनुभवसिद्धं प इति. इदानीम् अत एतत् चलच्चित्ररूपेण प्रदर्श्यते. इदं कण्ठस्थानम्, इदं जिह्वामूलं. यदि जिह्वामूलम् एवं कण्ठस्थानं स्पृशति तर्हि कवर्गः उत्पद्यते. एवमेव सर्वे वर्णाः अपि तत्तस्थानकरणसंयोगेनैव सर्वे जायन्ते. तदनन्तरं विवृतः. अत्र यद्यपि स्पृष्टता ईशस्पृष्टता विवृतता संवृतता च इति उक्तं, परं तत्र ईशस्पृष्टता अत्र वक्तव्या. परम् अत्र प्रथमतः विवृतप्रयत्नः निरूप्यते. करणं येन प्रयत्नेन स्थानान् न स्पृशति किन्तु दूरतो भवति सः विवृतः. जिह्वामूलादिकं करणं स्थानानि नैव स्पृशति किन्तु दूरतः एव गच्छति. अतः
येन प्रयत्नेन करणं न स्पृशति दूरतो एव गच्छति सः प्रयत्नः विवृतः प्रयत्नः इति कथ्यते। अनेन प्रयत्नेन व्यज्यमानाः वर्णाः के इति चेत् ह्रस्वम् अकारं विहाय सर्वे स्वराः एवं श श स ह। अस्य प्रयत्नस्य विवृतः प्रयत्नः इति कुतो नाम इति चेत् यदि ह्रस्वमकारं विहाय यदि अन्ये स्वराः उच्चार्यन्ते एवं चोषसः वर्णाः अपि उच्चार्यन्ते तर्हि अस्माभिः किं मुखस्य विवारो भवति एवं मुखस्य विवारो भवति। अत एव अस्य प्रयत्नस्य विवृतः प्रयत्नः इति नाम। तदपि अत्र दर्शयितुं शक्यते। श करणस्थानयोः संयोगः नास्ति, करणं तु अधोगतम्, अतः अस्य प्रयत्नस्य श इत्यस्य विवृतप्रयत्नः। एवं श इत्यत्रापि इतोपि अधोगतमस्ति करणं, तत्र स्थानकरणयोः संयोगः न सम्बन्धः नास्ति। एवं श स इत्यत्र अत्रापि संयोगः नास्ति। एवं ह इत्यत्रापि ह एवम् अन्ये स्वराः अत्र इतोप्यधोगतमस्ति करणं, तत्र करणस्थानयोः स्पर्शः नास्त्येव। अतः एते ह्रस्वमकारं विहाय सर्वेषां स्वराणाम् एवं श श स ह एतेषां वर्णानामपि विवृतः प्रयत्नः कथ्यते। तदनन्तरम् इदानीम् अत्र विवृतः प्रयत्नः उक्तः श श स ह वर्णानाम् एवम् अकारं ह्रस्वं विहाय सर्वे वर्णानाञ्च। तत्र यदि करणस्थानयोः संयोगः एव नास्ति तथा यकारस्य इदं स्थानं शकारस्य इदं स्थानं यकारस्य इदं करणं शकारस्य इदं करणम् इति कथं वक्तव्यम् इति चेत् अत्र स्थानस्वरसीमा अत्र अस्ति। अत्र स्वरसीमा यदि करणम् अत्र अधो गच्छति तर्हि कण्ठस्थानम् इत्युच्यते। यदा अत्र अधो गच्छति तर्हि मूर्धास्थानं, ये अत्र अधो गच्छति तर्हि तारुस्थानम्। एवम् अत्र यदि जिह्वा नाम करणम् अत्रैव अस्ति तदा अत्र संवृतप्रयत्नः, यदि अत्र एवं अत्र विवृतप्रयत्नः एवं ईजत्पृष्ठप्रयत्नः एवं विवृतप्रयत्नः इति। एवं करणस्थानयोः स्पर्शाभावेपि यस्य स्थानस्य सीम्निकरणभागः अधो गच्छति, यस्य स्थानस्य सीम्निकरणभागः अधो गच्छति तत् स्थानमिति निश्चीयते। यश्च भागः अधो गच्छति तत् करणमिति। नाम यस्य वर्णस्य उच्चारणकाले अत्र जिह्वामूलं वा जिह्वामध्यं वा जिह्वाग्रहः वा यदि यः भागः अधो गच्छति सः भागः अत्र सः भागः अस्य वर्णस्य स्थानकरणम् इत्युच्यते। सेयं स्वरसीमा स्थानसीमा च। अत्र ईषत्पृष्ठप्रयत्नः नाम कः चेत् करणं येन प्रयत्नेन स्थानानि ईशस्पृशति सः ईशस्पृष्टम्। आत्मकृतेन येन प्रयत्नेन करणं संपूर्णतया स्थानानि न स्पृशति किन्तु ईशत् स्पृशति, सः प्रयत्नः ईशत्पृष्ठप्रयत्नः इति कथ्यते। अनेन प्रयत्नेन व्यज्यमानानां यरलवानां वर्णानां नाम इदानीम् ईशत्पृष्ठप्रयत्नः चतुर्णामेव अस्ति, यकारस्य रकारस्य लकारस्य एवं वकारस्य च। एतेषां यरलवानाम् अन्तस्थवर्णाः इति नाम अस्ति। कुतो एतेषाम् अन्तस्थवर्णाः इति नाम इति चेत् अत्र करणस्य स्थानस्पर्शः नैव अस्ति। एवं करणं न विवृतवत् दूरतो गच्छति, किन्तु करणं मध्यस्थितेन करणेन एते उत्पद्यन्ते इति कृत्वा एतेषाम् अन्तस्थाः इति नाम अस्ति। अन्तस्थाः इति नाम न करणस्य स्थानस्पर्शः न वा ततो विवृतवत् दूरता, किन्तु अन्तः मध्ये स्थितेन करणेन उत्पद्यन्ते, अत एव एतेषाम् अन्तस्थाः इत्यपि नामान्तरमस्ति। अत एव एतेषाम् अर्धस्वराः इत्यपि नाम। एतेषाम् अर्धस्वराः इति नाम अस्ति।
यरलवानाम् अन्तस्थ अदो अर्धस्वराः इति नाम। कुतः एतेषाम् अर्धस्वराः इति नाम इति चेत् अत्र स्वराणां करणस्थानयोः स्पर्शः नैव भवति। अन्ये यरलवातिरिक्त ಹಿಂದೆ ಬಹಳ ಶಬ್ದ ಆಗ್ತಾ ಇದೆ, ಅದಕ್ಕೆ ನಿರೂಪಣೆ ಸರಿಯಾಗಿ ಕೇಳಿಸ್ತಾ ಇಲ್ಲ. ದಯಮಾಡಿ ಯಾರು ಶಬ್ದ ಮಾಡಬಾರ್ದು ಅಂತ ಕೇಳ್ಕೊಳ್ತಾ ಇದ್ದೀವಿ. अर्धस्वराः अत्र स्वराणाम् उच्चारण यदि स्वराणाम् उच्चारणं क्रियते तर्हि स्थानकरणयोः संयोगः नैव भवति, स्पर्शः नैव भवति। यदि कादयो मावसानाः वर्णाः उच्चार्यन्ते तर्हि करणस्थानयोः स्पर्शः सम्पूर्णतया भवति। परम् अस्य एतेषां यरलवानाम् उच्चारणसमये तु अर्धस्वराः नाम ईशस्पर्शः एव भवति करणस्थानयोः, अत एव एतेषाम् अर्धस्वराः इति नाम अस्ति। अस्मिन् समये एतदपि स्मर्तुं शक्यते। आङ्ग्लभाषायां स्कै ट्रै इत्यादिकम् अस्ति। तत्र वै इति व्यञ्जनं तत्र स्वरः नास्ति, परं स्वरं विनापि तत्र स्कै ट्रै इत्यादिकम् उच्चार्यते। परम् अतः एव तत्र तद्यत् उच्चार्यते तत्तु एतन्मूलकमेव अर्धस्वराः एतत् इति कृत्वा तेषां स्कै स्वराभावेपि तत्र प्रयोगः कर्तुं शक्यते। अतः एव तेषामेव नियतं सम्प्रसारणम्, एतेषामेव नियतं सम्प्रसारणम् अस्ति। यरलवानामेव नियतसम्प्रसारणमस्ति। अत्र चित्ररूपे दर्शितुं शक्यते। अत्र इदानीम् इदं करणम्, इदं स्थानं, तत्र करणस्थानयोः सम्पूर्णतया संयोगो नास्ति, न तु दूरतो गतं, किन्तु अत्र ईशस्पर्शः अनुभूयते। य इत्युच्यते ईशस्पर्शः अनुभूयते। एवं र अत्रापि एवम् ईशस्पर्शः, ल इत्यत्रापि ईशस्पर्शः, व इत्यत्रापि ईशस्पर्शः अनुभूयते एव। अतः एतेषां सम्प्रसारण एतेषाम् ऐशस्फुटप्रयत्नः अत्र अनुभवितुं शक्यते। प इति यदि उच्चार्यते तर्हि स्थानकरणयोः सम्पूर्णतया स्पर्शः अनुभवसिद्धः। प प इत्युच्यते चेत् यरलव एतेषाम् उच्चारणे सति ईशस्पर्शः अपि अनुभवसिद्धः। य र यदि उच्यते तर्हि ईशस्पर्शः अपि अनुभवसिद्धः। अत एव एतेषाम् ईशस्पृष्टप्रयत्नः अतः चलच्चित्ररूपेण प्रदर्श्यते। इदं जिह्वामध्यं यदि इदं तालुं स्थानं येन ईशत्पृष्ठप्रयत्नेनैव एतेपि उत्पद्यन्ते। करणं नाम जिह्वा येन प्रयत्नेन स्थानानि न स्पृशति नापि दूरतो गच्छति, यथा स्थानं भवति सः प्रयत्नः संवृतः प्रयत्नः इति कथ्यते। करणं जिह्वा येन प्रयत्नेन स्थानानि न स्पृशति नापि दूरतो गच्छति, किन्तु यथा स्थानं तिष्ठति सः संवृतः। अस्य प्रयत्नस्य संवृतः प्रयत्नः इति कुतो नाम इति चेत्, यदि अस्य अयं प्रयत्नः ह्रस्वस्य अकारस्यैव अस्ति, यदि अ इति वर्णः अस्य मुखस्य सङ्कुचितावस्था, अत एव अस्य संवृतः प्रयत्नः इति नाम। अस्य प्रयत्नस्य अयं विशेषः, अयं प्रयत्नः ह्रस्वस्य अकारस्यैव अयं प्रयत्नः कल्पितः। तदर्थमेव अयं प्रयत्नः एकस्य स्वरस्यैव अयं प्रयत्नः उ उच्चार्यते चेत् तर्हि इ ई उ ऊ इति वक्तव्यम्, एवम् अ इति वक्तव्यं। परम् अस्माभिः अ आ इत्युच्यते। कुतः इति चेत् एतदेव उत्तरम्। अकारस्य संवृतः प्रयत्नः, तस्य आकारस्य च विवारः प्रयत्नः, अत एव अ आ उच्चारणे भेदः। अकारोच्चारणे कस्यचन मुखावयवस्य व्यापारः न भवति, अत एव अस्य संवृतप्रयत्नः इति नाम। अत एव आबालवृद्धम् अनायासेन वक्तुं शक्यः। करणं स्थानानि न स्पृशति नापि दूरतो गच्छति, यथा स्थानं भवति, अत एव आबालवृद्धम् अकारः अनायासेन वक्तुं शक्यः एव।
अत्र स्थानमस्ति अयं प्रयत्नः संवृतः अयं एतेन प्रयत्नेन अकारः उत्पद्यते अस्य अकारस्य अयं माहात्म्यम् अत एव तस्य वैशिष्ट्यम् अक्षराणाम् अकारोऽस्मि इति अकारः सर्वभागात्मा इत्यादिना वर्णितं परमात्मना एव अकारः अक्षराणाम् अकारोऽस्मि इति परमात्मना उक्तम् एवम् अकारः सर्वभागात्मा इत्यपि परमात्मने वर्णितमस्ति अकारस्य अयं वैशिष्ट्यम् अत यथा अयम् अकारः सर्ववर्णविलक्षणः सर्वैः अनायासेन वक्तुं शक्यः इदानीं सर्ववर्णविलक्षणः कुतश्चेत् अकारः सर्ववर्णविलक्षणः कुतश्चेत् अयम् अस्य वर्णस्यैव एकः प्रयत्नः संवृतप्रयत्नः कल्पितः अतः अयं वर्णः सर्ववर्णविलक्षणः एवं सर्वैः अनायासेन वक्तुं शक्यः एवं भगवान् श्रीकृष्णः अपि सर्वपुरुषविलक्षणः सर्वोत्तमः सर्वैः अपि अनायासेन वक्तुं शक्यः न लक्ष्मीवत् क्लेशेन परमात्मा द्वाविमौ पुरुषो लोके इत्यादिना परमात्मा एव वदति अहं सर्वपुरुषविलक्षणः पुरुषोत्तमः इति परमात्मा एव वदति एवं परमात्मा सर्वोत्तमः यथा अकारः सर्वैः अनायासेन वक्तुं शक्यः एवं भगवान् अपि सर्वैः अपि अनायासेन सेवितुं शक्यः न लक्ष्मीवत् क्लेशेन परमात्मा एव वदति क्लेशोऽधिकरतस्तेषाम् अव्यक्तासक्तचेतसाम् इति परमात्मनैव उक्तं लक्ष्मी उपासनम् अत्यन्तक्लिष्टकरं परं परमात्मनः सेवा तु अत्यन्त सुशक्या इति कृत्वा परमात्मा सर्वपुरुषविलक्षणः सर्वोत्तमः सर्वैः अनायासेन सेवितुं शक्यः अत एव परमात्मा वदति अक्षराणाम् अकारोऽस्मि इति एतत् भाभ्यन्तरप्रयत्नस्य निरूपणं श्रीकृष्णार्पणमस्तु।